इदानीम् अस्याः भगवद्गीता कार्यशालायाः उद्घाटनसत्रानन्तरं प्रथमं सत्रम् आरभ्यते। अद्य सत्रत्रयं भविष्यति। तत्र प्रथमसत्रादारभ्य सत्रत्रयं यावत् एते महान्तः मतत्रयविचारणकुशलाः आगताः सन्ति। एते तत्तत् विषये तत्तन्मते विचारं करिष्यन्ति। इदानीं वस्तुगत्या तेषाम् इदानीम् आह्वानं क्रियते मया। तत्र अद्वैतवेदान्ते उपन्यासं कर्तुं विचारं कर्तुं कार्तिक् शर्माणः आगताः। तानहं प्रार्थये मञ्चम् अलङ्कुर्वन्तु इति। एते तावत् अत्रैव पठित्वा नाम अस्यामेव कलाशालायां वेदान्तविभागे अध्ययनं कृत्वा सर्वत्र प्रसिद्धाः वर्तन्ते। इदानीं एर्णाकुलं मध्ये तत्र चिन्मय विश्वविद्यालये कार्यं कुर्वन्तः सन्ति। तेभ्यः अहं कलाशालापक्षतः कार्यशालापक्षतश्च स्वागतं निवेदयामि। एवं विशिष्टाद्वैते उपन्यासं कर्तुं विशिष्टाद्वैतविचारं नाम तत्र विद्यमानविषयाणां विचारम् अस्मान् बोधयितुम् आगताः सन्ति। तिरुक्कोविलूर् देहलीश रामानुजाचार्याः स्वामिनः ते जीयर् स्वामिनः आगताः सन्ति। तानहं प्रार्थये मञ्चम् अलङ्कुर्वन्तु इति। ते तावत् न्यायशास्त्रे प्रवीणाः सन्ति। तेषाम् अध्ययनं के.ई. देवनाथाचार्याणां समीपे अभवत्। न्यायं समाप्य तत्रैव तेषाम् अधीने एव विशिष्टाद्वैतम् अपि ते अधीतवन्तः सन्ति। न केवलं शास्त्रेषु अपि च यद्यपि साहित्यमपि शास्त्रं वर्तते, काव्ये एवं साहित्यशास्त्रे च प्रवीणाः सन्ति। तत्रैव इदानीं देहलीशपुर्यां नाम तिरुक्कोविलूर् इति प्रसिद्धे तत्रैव स्थित्वा जीयर् पदवीम् अलङ्कुर्वन्तः वर्तन्ते। तत्रैव कांश्चन छात्रान् उद्बोधयन्तः सन्ति न्यायशास्त्रे विशिष्टाद्वैते च। तादृश नानामहिमयुक्ताः वर्तन्ते। तेषां विषये बहु वक्तव्यं भवति। ममापि परिचयः वर्तते तेषां कुटुम्बे तेषां प्रतिजनानाम् एवं तथा तत्र परनूर्तः तत्र अस्माकं तत्र यदा गमनं भवति देहलीशपुर्यां तदानीं तेषां तथा परिचयः वर्तते। तादृश विद्वांसः वर्तन्ते। तेभ्यः अहं पुनरेकवारं कार्यशालापक्षतः कलाशालापक्षतश्च स्वागतं निवेदयामि। एवं द्वैतवेदान्ते विचारं कर्तुम् आगताः सन्ति अस्माकं परममित्रभूताः वासुदेवभट्टगिरिमहोदयाः। तानहं प्रार्थये अधिमञ्चम् उपविश्य सभामिमाम् अलङ्कुर्वन्तु इति। ते तावत् अस्माकं परिचिताः एव सन्ति। न्यायकुसुमाञ्जलि सङ्गोष्ठ्याम् आगताः विद्वद्वरेण्याः द्वैतशास्त्रे एवं न्यायशास्त्रे च अतीव प्रवीणाः सन्ति। एतेषां सर्वेषां बिरुदः उपाधयः बहवः वर्तन्ते, बह्व्यः सन्ति। तदर्थमेव महान् कालः गच्छेत् इति कृत्वा अहं एतावता समापयामि। आगतेभ्यः आचार्येभ्यः मदत्रयनिष्णातेभ्यः एवम् अन्येभ्यः अस्माकं प्राचार्येभ्यः सर्वेभ्यः स्वागतं निवेद्य तानहं प्रार्थये स्वकीयं विचारं प्रस्तुवन्तु इति। नमस्कारः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। नारायणः परो व्यक्तादण्डमव्यक्तसम्भवम् अण्डस्यान्तस्त्विमे लोकाः सप्तद्वीपा च मेदिनी। श्रीगुरुभ्यो नमः। प्रथमाध्याये भगवद्गीतायां प्रथमाध्याये प्रथमाध्याये विद्यमानानां श्लोकानां सारः। तत्र च तत्प्रसङ्गे कर्तव्याः अद्वैतपक्षे स्थित्वा कर्तव्याः ये विशिष्टविचाराः तान् अहम् अत्र उपस्थापयिष्यामि। तत्र एवं विभक्तमस्ति। गीताशास्त्रस्य आरम्भः कुतः आरम्भश्च कुत्र इति विचारद्वयम् अपि क्रियते प्रसङ्गात्। महता संरम्भेण युद्धभूमौ आगतस्य अर्जुनस्य युद्धरूपक्रिया न जाता यतो हि द्वौ प्रतिबन्धकौ स्तः इति अवगन्तुं शक्यते। तर्हि युद्धानुकूला कृतिस्तु वर्तते, परन्तु कृतिः कार्यं न जनयति प्रतिबन्धकसद्भावात्।
प्रतिबन्धकाभावविशिष्टा हि सामग्री कार्यं जनयति, प्रकृते च प्रतिबन्धकद्वयं वर्तते। परन्तु आदौ कृतिः अस्ति वा इत्येतत् द्रष्टव्यं। कृतिस्तु वर्तते, युद्धानुकूला कृतिस्तु वर्तते। कथम्? एवम् अस्ति श्लोकः, सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतन्निरीक्षेऽहं योद्धुकामान् अवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानान् अवेक्षेऽहं य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः इति कथनं तु वर्तते। तर्हि अवश्यम् एतद्वचनेन इदम् अनुमातुं शक्यते अर्जुनस्य युद्धानुकूला कृतिस्तु वर्तते इति। परन्तु कृतिश्च न जायते इत्यपि दृश्यते। तर्हि तत्र प्रतिबन्धकम् अस्ति इति अवश्यम् अनुमातव्यं। तत् किं प्रतिबन्धकम् इति चेत् शोकमोहौ इति अवगन्तुं शक्यते। तत्र शोकः मानससन्तापरूपः दुःखमेव, मोहः इति भ्रमः। भ्रमः अपि द्विविधः भ्रमः अर्जुनस्य वर्तते। एकः भ्रमस्तु संसारः सत्यः, ते आत्मधर्मः कर्तृत्वादयः अपि सत्याः इति भ्रमः। इत्युक्ते कर्तृत्वादिधर्मः यः वर्तते तद् आत्मनि वर्तते इति एकः भ्रमः, तच्च सत्यम् इत्यपि अपरः भ्रमः। तर्हि कर्तृत्वादिधर्माणाम् आत्मनि विद्यमानत्वं, तेषाञ्च धर्माणां सत्यत्वम् इति एकः सर्वप्राणिसाधारणः भ्रमः वर्तते। इदं तु परमानन्दस्वरूप आत्मविषयक अज्ञानजन्यः भ्रमः सर्वप्राणिसाधारणः अस्त्येव अर्जुनस्य। द्वितीयः भ्रमः असाधारणः भ्रमः वर्तते। असाधारणः भ्रमः कथम् इत्यपि वक्तव्यं। तत्रापि द्विविधः असाधारणभ्रमः वर्तते। युद्धे अधर्मत्वभ्रमः, भिक्षाटने च धर्मत्वभ्रमः इति भ्रमद्वयं वर्तते। तथा च आहत्य इदानीं प्रतिबन्धकचतुष्टयमस्ति। भ्रमत्रयम् एकः शोकश्च। भ्रमत्रयं कथम्? आदौ सर्वप्राणिसाधारणः भ्रमः, युद्धे अधर्मत्वभ्रमः, भिक्षाटने च धर्मत्वभ्रमः, पुनश्च शोकः इति प्रतिबन्धकचतुष्टयमस्ति। एतत् प्रतिबन्धकचतुष्टयप्रतिपादनाय प्रथमः अध्यायः। वस्तुतः प्रथमाध्यायः इत्येव न, अशोच्यानन्वशोचस्तुम् इत्यतः प्राक् विद्यमानः श्लोकः सर्वोऽपि तदर्थम् इदानीम् उपयुक्तः अस्ति। अस्तु, तत् कथम् इति उपपादनीयमस्ति। तत्र असाधारणभ्रमे एकः भ्रमः उक्तः, युद्धे अधर्मत्वभ्रमः। तत् अर्जुनस्य वर्तते इति कथं ज्ञायते? एवमस्ति। एवम् अर्जुनस्य वचनं वर्तते, न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे। श्रेयस्करं, वस्तुतस्तु अयं तु क्षत्रियः, युद्धं तु श्रेयस्करं, परन्तु श्रेयस्करत्ववति युद्धे सः श्रेयस्करत्वाभावं पश्यति। तर्हि अवश्यम् अयं भ्रमस्तु अर्जुनस्य वर्तते। अग्रिमं वाक्यम्, एतान् न हन्तुमिच्छामि घनतोऽपि मधुसूदन निहत्य धार्तराष्ट्रान् नः का प्रीतिः स्यात् जनार्दन पापमेव आश्रयेदस्मान् हत्वैतान् आततायिनः। इत्युक्ते तत्र धर्मे सः श्रेयस्करत्वं न पश्यति इत्येतावन्मात्रं न, पापजनकत्वमपि सः पश्यति इति स्पष्टम्। तस्मान्नर्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् यद्यप्येते न पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापात् अस्मात् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिः जनार्दनः इति वचनात् अवश्यं सः युद्धे अधर्मत्वं पश्यति। तत्रापि सः अधर्मत्वे प्राधान्येन हेतुत्रयमेव निर्दिष्टवान् अस्ति। तत्र एकः हेतुः वर्तते स्वबन्धुवधः, अवश्यं स्पष्टम् एतेभ्यः श्लोकेभ्यः, मित्रद्रोहः, कुलक्षयश्च। तर्हि इदं त्रयं सम्पादयति इदं युद्धं, तर्हि अवश्यम् इदं युद्धम् अवश्यम् अधर्मः एव स्यात् इति अर्जुनस्य आशयः। तथा च एतादृशभ्रमः अर्जुनस्य वर्तते। तत्रापि इदमपि अवगन्तुं शक्यते, तत्र कुलक्षयरूपदोषस्य महापापजनकत्वम् अर्जुनः मन्यते। यतोहि तमेव दोषं सः अनेकैः श्लोकैः कथयति, उपसंहारं च करोति। उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुम अहो बत महत्पापं कर्तुं व्यवसिता वयं
यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः तर्हि यद्यपि स्वबन्धुवधः मित्रद्रोहः कुलक्षयः इति हेतुत्रयं सः पश्यति, कुलक्षयरूपं दोषे सः महापापजनकत्वम् अपि सः मन्यते इत्येतद् अवगन्तुं शक्यते। तथा च युद्धे अधर्मत्वभ्रमस्तु अर्जुनस्य वर्तते इत्येतत् स्पष्टमिति एकः असाधारणभ्रमः मया निरूपितः। अपरः भ्रमः अस्ति अर्जुनस्य भैक्ष्ये स्वधर्मत्वभ्रमः। नाम भिक्षाटनं नाम सन्न्यासः इति सन्न्यासस्य उपलक्षणम्। गुरून् अहत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् इति वर्तते। तथा च स्पष्टं सः सन्न्यासस्य स्वधर्मत्वम् अपि मन्यते इति कृत्वा वस्तुतस्तु क्षत्रियः तस्य प्रकृते इदानीं नैव सन्न्यासः प्रसक्तः, तथापि सः स्वधर्मत्वं मन्यते इति द्वितीयः असाधारणभ्रमः। अस्तु भ्रमस्तु इदानीं जातः, भ्रमसामग्री का इत्युक्ते दोषादिघटितसामग्री एव भ्रमं जनयति। प्रकृते कः दोषः सामग्री अन्तर्गतः वर्तते एतादृश असाधारणभ्रमं जनयितुमिति चेत् करुणारूपः दोषः प्रकृते अस्थाने आगतः अर्जुनस्य। तथा च करुणादिघटितदोषसामग्री एव प्रकृते वर्तते। कथं करुणा कथम् अवगम्यते? तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धून् अवस्थितान् कृपया परयाविष्टो विषीदन्निदमब्रवीत्। ते तं तथा कृपयाविष्टमश्रुपूर्णकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः इत्यनेन अवश्यं तत्र कृपापि अर्जुनस्य वर्तते इत्येतत् अवगम्यते। वस्तुतस्तु कृपा इत्येव न, तत्र कृपादिदोषः अहङ्कारः ममकारः इत्यपि महान् दोषः अपरः वर्तते एव। तथा च एतादृश अहङ्कारः ममकारः अस्ति इति स्पष्टं पूर्वोक्तेभ्यः श्लोकेभ्यः स्पष्टमस्ति। तर्हि कृपा अहङ्कारः ममकारः इत्यादि घटितसामग्रीजन्यः अयं भ्रमः अवश्यं वर्तते। इदानीं तथा च भ्रमत्रयं वर्तते इत्येतत् निरूपितं। दोषसामग्री अपि उक्ता। इदानीं शोकः अपि अर्जुनस्य वर्तते इत्येतत् स्पष्टं। कथम् इति चेत् अग्रिमवचनेभ्यः दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः एवमुक्त्वार्जुनः सङ्घे रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नमानसः तं तथा कृपयाविष्टमश्रुपूर्णकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। अग्रिमः न हि प्रपश्यामि ममापनुद्यात्। इदं सर्वम् अन्यस्य वचनम् इति चिन्तयामः। अर्जुनः स्वयं कथयति अनन्तरं न हि प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्नमृद्धं राज्यं सुराणाम् अपि चाधिपत्यम् इत्यादिभिः वचनैः। तथा च अवश्यं शोकः अपि वर्तते इत्येतत् प्रतिबन्धकचतुष्टयवशात् युद्धानुकूला कृतिः अस्ति चेदपि युद्धरूपक्रिया न जायते इत्येतत् दृश्यते। तत्र इदं द्रष्टुं शक्यते यद्यपि एतत् प्रतिबन्धकचतुष्टयप्रतिपादनाय श्लोकाः प्रवृत्ताः तथापि शोकरूपप्रतिबन्धकं प्रदर्शयितुमेव अधिकाः श्लोकाः प्रकृते उपयुक्ताः। तदपि उचितं, यतोहि इदानीं शोकनिवृत्तिः एव इदानीं शास्त्रस्य प्रयोजनं, दुःखनिवृत्तिः। तथा च निवर्त्यमानस्य दुःखस्यैव सम्यक् उपस्थापनं कर्तव्यमिति कृत्वा तदर्थम् अनेकाः श्लोकाः तदर्थं प्रवृत्ताः इति वक्तुं शक्यते। भगवत्पादैः अपि उक्तम् अत्र दृष्ट्वा तु पाण्डवानीकमित्यारभ्य यावत् न योत्स्य इति गोविन्दमुक्त्वा तूष्णीं बभूवः इत्येतदन्तः प्राणिनां शोकमोहादिसंसारबीजभूतदोषोद्भवकारणप्रदर्शनार्थत्वेन व्याख्येयो ग्रन्थः इति। तथा च इदं सर्वं मनसि निधाय एव भाष्यकारैः इदं वाक्यमपि रचितम् इत्यवगन्तुं शक्यते। तथा च एवं स्थिते इदानीं भगवता किम् उपदेष्टव्यम्? इदानीं भ्रमत्रयं प्रतिबन्धकचतुष्टयं निवर्तनीयमस्ति। तन्मध्ये तु प्रतिबन्धकत्रयं तु भ्रमरूपः। तर्हि एतत् भ्रमत्रयं निवर्तनीयमस्ति। तर्हि आत्मविषयक अज्ञानजन्यः
सत्यत्वादि विभ्रमः वर्तते, संसारविशेषकसत्यत्वादि प्रकारकभ्रमः वर्तते, स तु निवर्तनीयः। तत्तु आत्मज्ञाने आत्मस्वरूप उपदेशेन भवति इति कृत्वा इतः परम् आत्मस्वरूपम् उपदिशति इति तदर्थं गीताशास्त्रस्य प्रवृत्तिः। एवमेव युद्धे इदानीं धर्मत्वम् अपि उपदेष्टव्यमस्ति, यतोहि युद्धे इदानीम् अधर्मत्वभ्रमः वर्तते, तर्हि सः भ्रमः निवर्तनीयः इति कृत्वा धर्मत्वम् उपदेष्टव्यम् इति कृत्वा सा प्रमा उत्पादनीया अस्ति। युद्धे धर्मत्वप्रमा उत्पादनीया अस्ति, तदर्थम् उपदेशः। एवमेव सन्न्यासे सः स्वधर्मत्वं पश्यति इति तत्र अधर्मत्वं प्रतिपादनीयमस्ति इति कृत्वा सन्न्यासे अधर्मत्वप्रमा च अर्जुनस्य उत्पादनीया वर्तते। शोकस्य तु भ्रमनिवृत्त्या एव निवृत्तिः भवति इति कृत्वा शोकस्य कृते पृथक् उपदेशः कश्चन नापेक्षितः इति कृत्वा प्रकृते इदानीं भ्रमनिवृत्तौ सत्यां शोकः अपि निवर्तते, कारणनिवृत्तौ शोकः अपि निवर्तते इति कृत्वा प्रतिबन्धकचतुष्टयनिवृत्त्यर्थं किं कर्तव्यम्? उपदेशत्रयम्। आत्मस्वरूपविषयक उपदेशः कर्तव्यः अस्ति, युद्धं धर्मः इति उपदेशः कर्तव्यः अस्ति, सन्न्यासः अधर्मः इति उपदेशः कर्तव्यः अस्ति इत्येतदर्थम् अत्र उपदेशः आरभ्यते इति स्थितिः वर्तते। अत्र च यदि एवम् आक्षेपः स्यात्, अत्र वस्तुतः अर्जुनस्य मम युद्धम् अधर्म एव, मम भिक्षाटनं धर्म एव इति निश्चयस्तु वक्तुं न शक्यते। कुतः इति चेत् एवम् असाधारणभ्रमद्वयम् उपपादितं, परन्तु कदाचित् एवं वक्तुं न शक्येत इति आक्षेपः स्यात्। कुतः? एवम् अस्ति वाक्यम् अर्जुनस्य, न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदिवा नो जयेयुः यानेव हत्वा न जिजीविषामस्तेव स्थिताः प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान् निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधिमान् त्वां प्रपन्नम् इति वर्तते। तथा च वस्तुतः मम युद्धं धर्म एव, मम युद्धम् अधर्म एव, सन्न्यासः मम धर्म एव इति निश्चयोऽपि नास्ति। इदानीं युद्धं मम धर्मो न वा सन्न्यासः मम धर्मो न वा इति संशयः एव वर्तते इति कृत्वा असाधारणभ्रमत्रयम् इति कथनम् अयुक्तम् इति उच्यते चेत् तर्हि तथैव अस्तु। सर्वप्राणिसाधारणः एकभ्रमः अर्जुनस्य निवर्तनीयः, संशयः अपि निवर्तनीयः अस्ति, शोकः अपि निवर्तनीयः अस्ति। उपदेशस्तु पूर्वोक्तरीत्या एव वक्तव्यमस्ति। तथा च सति पूर्वोक्तश्लोकास्तु संशयकारणीभूतकोटिद्वयोपस्थापकाः इति वक्तव्यम्। तथा च सति एवं प्रतिबन्धकत्रयं वर्तते, तथा च पुनः प्रवृत्तिः अर्जुनस्य न जायते इत्येतत्। एतदर्थं गीताशास्त्रस्य आरम्भः अपेक्षितः इति स्थितिः। वस्तुतस्तु अत्र अयम् उपदेशः केवलम् अर्जुनस्यैव इति वक्तुं न युक्तं, किन्तु अर्जुनं निमित्तीकृत्य सर्वेषां प्राणिनाम् इत्येव वक्तव्यं। यतोहि यद्यपि प्रकृते यत् प्रतिबन्धकचतुष्टयमस्ति, इदं प्रतिबन्धकचतुष्टयम् अथवा प्रतिबन्धकत्रयं मतभेदेन, इदं सर्वं न केवलम् अर्जुनस्य किन्तु सर्वेषां संसारिणाम् अस्त्येव। सर्वप्राणिसाधारणः भ्रमस्तु सर्वेषां संसारिणाम् अस्त्येव। अन्यदपि वक्तव्यम्। इदानीं सर्वप्राणिसाधारणः यः भ्रमः, सः भ्रमः केन श्लोकेन प्रदर्श्यते इत्युक्ते श्लोकान्तरं तदर्थं न प्रदर्शनीयं। वस्तुतः आदितः आरभ्य एव इदं ज्ञातुं शक्यते अर्जुनस्य अहङ्कारः ममकारस्तु वर्तते इति कृत्वा तद्घटितसामग्र्या अयं भ्रमस्तु सर्वप्राणिसाधारणः अस्ति इति अवगन्तुं शक्यते इति कृत्वा सर्वप्राणिसाधारणः यः भ्रमः तत्प्रदर्शनाय तु श्लोकान्तरं न प्रदर्शनीयमिति कृत्वा तन्न प्रदर्शितम्। अस्तु, तथा च प्रकृते इदं प्रतिबन्धकचतुष्टयं यदुक्तं तत् न केवलम् अर्जुनस्य किन्तु सर्वेषां संसारिणां भवत्येव। सर्वप्राणिसाधारणः भ्रमस्तु भवत्येव। यद्यपि सर्वेषां तत्र युद्धे अधर्मत्वभ्रमः इत्यादिकं न स्यात्, परन्तु धर्मविशेषे अधर्मत्वभ्रमः, अधर्मविशेषे च धर्मत्वभ्रमः, तेन च शोकः इति तु सर्वेषां तुल्यमेवेति कृत्वा इदं तत्तत् प्रवृत्तिं प्रति यत् प्रतिबन्धकचतुष्टयम् इदानीं यदुक्तं तत् सर्वेषां भवत्येवेति कृत्वा न केवलमयम् अर्जुनाय उपदेशः, किन्तु अर्जुनं निमित्तीकृत्य सर्वेषां संसारिणां कृते अयम् उपदेशः इत्येव वक्तुं युक्तं। तथैव भाष्यकाराणामपि आशयः अस्ति। अत्र भगवत्पादैः उक्तं स्वप्रयोजनाभावेपि भूतानुजिघृक्षया वैदिकं धर्मद्वयम् अर्जुनाय शोकमहोदधौ निमग्नाय उपदिदेश गुणाधिकैः गृहीतः अनुष्ठीयमानश्च धर्मः प्रचयं गमिष्यति इति। तथा च इदानीम् अर्जुनः गुणाधिकः,
अर्जुनः यदि धर्मम् अनुतिष्ठति तर्हि यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जनः इति न्यायेन अन्येपि अनुतिष्ठन्ति इति कृत्वा अन्येषामपि इदानीं दुःखनिवृत्तिः स्यादेव इति कृत्वा न केवलम् अर्जुनस्य दुःखनिवृत्त्यर्थम् अयम् उपदेशः किन्तु सर्वेषां संसारिणां दुःखनिवृत्त्यर्थम् इत्येव वक्तव्यम्। उक्तं च पुनः भगवत्पादैः एव अशोच्यान् इति श्लोकस्य अशोच्यानन्वशोचस्त्वम् इति श्लोकस्य व्याख्यानावसरे अवतरणावसरे तथा च सर्वप्राणिनां शोकमोहादिदोषाविष्टचेतसां स्वभावतः एव स्वधर्मपरित्यागः प्रतिषिद्धसेवा च स्यात्। स्वधर्मे प्रवृत्तानामपि तेषां वाङ्मनःकायादीनां प्रवृत्तिः फलाभिसन्धिपूर्विका एव साहङ्कारा च भवति। तत्रैवं सति धर्माधर्मोपचयात् इष्टानिष्टजन्म सुखदुःखसम्प्राप्तिलक्षणः संसारः अनुपरतः भवतीत्यतः संसारबीजभूतौ शोकमोहौ तयोश्च सर्वकर्मसन्न्यासपूर्वकात् आत्मज्ञानात् न अन्यतः निवृत्तिः इति तदुपदिदिक्षुः सर्वलोकानुग्रहार्थम् अर्जुनं निमित्तीकृत्य आह भगवान् वासुदेवः अशोच्यान् इत्यादि। तथा च केवलम् अर्जुनस्यैव कृते अयम् उपदेशः इति तु भाष्यकाराणाम् अपि न अभिप्रायः किन्तु सर्वेषां कृते इत्येव अभिप्रायः अस्ति। तथा च एवं रीत्या एतत् मतभेदेन नाम आशयभेदेन प्रतिबन्धकचतुष्टयप्रतिपादनाय वा निवर्तनाय वा प्रतिबन्धकत्रयनिवर्तनाय वा शास्त्रस्य उपदेशः कर्तव्यः इति स्थितिः। एवं स्थिते शास्त्रारम्भः कुत्र इत्येतदपि चिन्तनीयमस्ति। तत्र एवं अद्वैतिनां पक्षः अशोच्यान् अन्वशोचस्त्वम् इत्यारभ्य एव शास्त्रारम्भः। अशोच्यान् द्वितीयाध्यायस्य 11 श्लोकः अस्ति। अशोच्यान् अन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासून् अगतासूंश्च नानुशोचन्ति पण्डिताः इति एतावत्पर्यन्तम् इति अस्मात् श्लोकात् आरभ्यैव गीताशास्त्रस्य आरम्भः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इति एतावत्पर्यन्तं। ततः प्राक् विद्यमाना तु आख्यायिका एव इति आशयः अस्ति। अत एव भगवत्पादैः उक्तं पूर्वमुक्तं वाक्यं दृष्ट्वा तु पाण्डवानीकम् इत्यारभ्य नयोत्स्य इति गोविन्दमुक्त्वा तूष्णीं बभूवः इत्येतदन्तः प्राणिनां शोकमोहादिसंसारबीजभूतदोषोद्भवकारणप्रदर्शनार्थत्वेन व्याख्येयः ग्रन्थः इति। तथा च एतदर्थम् एतादृश अवतरणं कर्तुं यद्यदपेक्षितम् उपदेशः किमर्थः इति प्रसङ्गं सम्पादयितुम् आख्यायिका अस्ति। इतः प्राक् तु शास्त्रारम्भः इति। आख्यायिकाश्च किं प्रयोजनं? तत्र केनोपनिषद्भाष्ये भाष्यकारैः एवम् उक्तम् एवं प्रयोजनानि प्रदर्शितानि। तत्र विद्यमान आख्यायिका किमर्था इति प्रश्नं कृत्वा एवं प्रयोजनानि प्रदर्शितानि। ब्रह्म अज्ञातत्वात् असदेव इति व्यामोहनिवर्तनाय, ब्रह्म तु अज्ञातं तस्मात् तत् असदेव भवति इति व्यामोहनिवर्तनाय इयम् आख्यायिका। ब्रह्मविद्यायाः स्तुतये इति द्वितीयं प्रयोजनं। ब्रह्मणः दुर्विज्ञेयत्वप्रदर्शनाय वक्ष्यमाण उपासना विधिपरत्वं वा अथवा कर्तृत्वभोक्तृत्वाद्यभिमानः मिथ्या इत्येतत् प्रदर्शनाय वा अत्र आख्यायिका अस्ति इति तत्र उक्तं। तर्हि तस्य तदनुसन्धाने सति प्रकृते इदानीम् अत्र किं वक्तुं शक्यते? विद्यास्तुत्यर्थत्वमपि इदानीम् आख्यायिकाः यद्यपि पूर्वोक्तरीत्या निवर्त्यमानप्रतिबन्धकचतुष्टयोपस्थापनम् इति तु एकं प्रयोजनमस्ति एव, तद्विनापि इदानीम् एवं रीत्या विद्यास्तुत्यर्थत्वमपि वक्तुं शक्यते। तत्र मधुसूदन्याम् एवम् उक्तम् आचार्यैः भगवदर्जुनसंवादरूपा च आख्यायिका विद्यास्तुत्यर्था जनकयाज्ञवल्क्यसंवादादिवत् उपनिषत्सु। आख्यायिकात्वात् इति हेतुना अनुमानप्रयोगः इत्येव भाति। कथं प्रसिद्धमहानुभावोऽपि अर्जुनः राज्यगुरुपुत्रमित्रादिषु अहम् येषां मम एते इत्येवं प्रत्ययनिमित्तस्नेहनिमित्ताभ्यां शोकमोहाभ्याम् अभिभूतविवेकविज्ञानः स्वत एव क्षत्रधर्मे युद्धे प्रवृत्तोऽपि तस्मात् युद्धात् उपरराम। परधर्मञ्च भिक्षाजीवनादि क्षत्रियं प्रति प्रतिषिद्धं कर्तुं प्रववृते। तथा च महति अनर्थे मग्नः अभूत्। भगवदुपदेशाच्च इमां विद्यां लब्ध्वा शोकमोहौ अपनीय पुनः स्वधर्मे प्रवृत्तः कृतकृत्यो बभूव इति प्रशस्ततरा इयं महाप्रयोजना विद्या
इति स्तूयते इत्येवं विद्यास्तुत्यर्थत्वम् आख्यायिकायाः आचार्यैः उक्तम्। तथा च एतावत्पर्यन्तम् आख्यायिका अशोच्यानित्यारभ्य तु इदानीं शास्त्रारम्भः इति स्थितिः। अस्तु, अशोच्यानित्यत्र शास्त्रारम्भः भवितुमर्हति वा इति चेत् भवितुमर्हति, यतोहि हितोपदेशपरत्वात् तस्य। हितशासनात् हि शास्त्रम् उच्यते, अस्य च श्लोकस्य हितशासकत्वम् अस्ति एव, तत् हिततमशासकत्वम् अस्ति एव। मोक्षो हि हिततमः, मोक्षश्च शोकनिवृत्तिः, तथा च शोकनिवृत्तिः अस्मिन् श्लोके उपदिश्यते एव। अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पंडिताः इति वर्तते। तर्हि पंडिताः नानुशोचन्ति, तर्हि पाण्डित्यम् इदानीं विधीयते। तर्हि शोकनिवृत्तिं प्रति इदानीं पाण्डित्यं कारणमस्ति इति कार्यकारणभावः अवगम्यते। तथा च प्रकृते एतादृशस्य कार्यकारणभावस्य प्रतिपाद्यमानत्वात् शोकनिवृत्तिरूपं हिततमं वस्तु उपस्थाप्यते इति कृत्वा हितोपदेशः अत्र अस्ति इति कृत्वा अस्य श्लोकस्य हितोपदेशरूपत्वादेव शास्त्रारम्भः अत्र वक्तुं शक्यते इति। अतः शास्त्रत्वमस्ति। परन्तु अत्र एवम् आक्षेपः अपि भवितुमर्हति, अत्र शास्त्रारम्भः इति वक्तुं न शक्यते, अग्रिमश्लोके शास्त्रारम्भः भवतु इति। कुतः इति चेत् अत्र पूर्वं वाक्यं वर्तते, प्रहसन्निव भारत इति पूर्वश्लोकम् अनुसन्धाय, पूर्वश्लोकः यदि अनुसन्धीयते चेत् एवं निर्णयः भविष्यति। कथम् इति एकवारम् इति उच्यते। तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तम् इदं वचः इति दशमश्लोकः। तदुत्तरम् अशोच्यानन्वशोचस्त्वम् इति प्रकृतश्लोकः। तथा च पूर्वं प्रहसन्निव भारत इति वाक्यं वर्तते, तस्य च वाक्यस्य इदानीम् अशोच्यानन्वशोचस्त्वम् इति वाक्येन सह एकवाक्यता कल्पनीया अस्ति। तथा च एकवाक्यतां कल्पयित्वा कथम् अर्थः वर्ण्यते, अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतासूंश्च नानुशोचन्ति पंडिताः इति प्रहसन्निव इदानीं हृषीकेशः उवाच। किम् उवाच? सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। इदं वचः किं वचः इत्युक्ते इदानीम् इदं शब्देन कः श्लोकः स्वीकर्तव्यः इत्युक्ते अशोच्यान् इति श्लोकः न, किन्तु तदग्रिमश्लोकः नत्वेवाहं जातुनासम् इति श्लोकः। तथा च अनयोः एकवाक्यता च वर्तते। तथा च एवं रीत्या अत्र परिहासस्य क्रियमाणत्वात् अशोच्यान् इति श्लोकस्य च परिहास कीदृशः परिहासः इत्येतत् प्रदर्शनपरत्वात् एकवाक्यतां कृत्वा अग्रिमश्लोकः एव इदानीम् इदं वचः इत्यनेन प्रतिपाद्यते। तथा च अत्र तु शास्त्रारम्भः नास्ति, केवलं परिहासपरत्वमेव अस्य श्लोकस्य वर्तते इति एतत् वक्तुं शक्यते। तथा च अस्य श्लोकस्य शास्त्रारम्भत्वं नास्ति, किन्तु नत्वेवाहम् इति श्लोकस्य तत्र तु शास्त्रत्वम् अस्ति एव। नत्वेवाहम् इत्यत्र तथा आत्मस्वरूपम् उपदिश्यते इति कृत्वा तथा च ततः शास्त्रारम्भो भवतु इति आक्षेपः कर्तुं शक्यते। परन्तु तथा न, अस्यापि श्लोकस्य शास्त्रत्वम् अवश्यं वक्तव्यम् इत्यत्र कानिचन कारणानि उच्यन्ते। अत्र प्रथमं किम् इत्युक्ते, यदि एवम् एकवाक्यता उच्यते तर्हि सर्वनाम्नः अव्यवहितप्रतिपादकपरामर्शकत्वम् इदानीं त्यक्तं स्यात्। उत्सर्गतः सर्वनाम अव्यवहितं पूर्वं शब्दतः प्रधानं परामृशति इति वर्तते। उत्सर्गत्यागे सति प्रकरिष्यमाणमपि परामृशति। तत्रापि तत् प्रकृतत्व अंशे संकोचः क्रियेत चेदपि इदानीम् अव्यवहितत्व अंशे यदि संकोचः न कर्तव्यः तर्हि तत् संरक्षणीय एव। उत्सर्गः त्यज्यते इत्युक्ते उत्सर्गः यस्मिन् अंशे त्यक्तव्यः तस्मिन्नेव खलु अंशे त्यक्तव्यः बाधकानुसारेण। इदानीं प्रकृते सर्वैः अपि इदानीम् इदम् इति सर्वनाम्नः प्रकृतपरामर्शकत्वं तु त्यक्तव्यमेव, पूर्वप्रकृतपरामर्शकत्वं त्यक्तव्यमेव। यतोहि इतः परं विद्यमानं वाक्यमेव इदं शब्देन परामृश्यते सर्वैरपि। तर्हि तत् किं वाक्यं भवतु इत्युक्ते अव्यवहितश्लोक एव प्रकृते उपपादयितुं स्वीकर्तुं शक्यते इदं शब्देन इति कृत्वा किमर्थम् अव्यवहितत्वांशेऽपि इदानीं परित्यागः क्रियते, तन्नापेक्षितं। तथा च यस्मिन्नंश उत्सर्गनियमस्वरूपे यस्मिन्नंशे बाधकं सः अंशः परित्यक्तव्यः, न तु अंशान्तरम् इति कृत्वा। तथा च सति प्रकृते पूर्वोक्तरीत्या हितोपदेशत्वरूपं हितशासकत्वम् अशोच्यान् इति श्लोकस्य वर्तते इति कृत्वा इदं शब्देन तत् परामृष्टुं शक्यते इति कृत्वा तदेव परामृश्यताम् इति एकं। पुनश्च इति शब्दाध्याहारः अपि कर्तव्यः भवति। अशोच्यान् अन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे इति प्रहसन्निव इति
तत्र इति शब्दं स्वीकृत्यैव इति शब्दम् अध्याहृत्यैव एकवाक्यता वक्तव्या इति कृत्वा अयम् एकः दोषः वर्तते। किञ्च यदि परिहासपरत्वं यदि स्यात् तर्हि गतासु न गतासूंश्च नानुशोचन्ति पण्डिताः इत्यस्य अंशस्यापि इदानीं केवलपरिहासपरत्वं स्यात्। तत्सर्वैः अपि तद्वाक्यं तत्र किं शोकनिवृत्तिरूपशास्त्रप्रयोजनप्रदर्शनपरतया व्याख्यातुं शक्यते इत्यस्यां स्थितौ किमर्थं तदपि परिहासपरम् इति वक्तव्यम्। अतः तस्यापि परिहासपरत्वं यदि उच्यते तर्हि तदपि अनुचितम् इत्येव भाति। किञ्च इव शब्दः अस्ति इति कृत्वा प्रहसन्निव भारत इति इव शब्दः वर्तते। तथा च इव शब्देन किम् अवगम्यते इति चेत् अत्र वस्तुतः परिहासो न विवक्षितः इति च अवगम्यते। तत् कथम् इत्युक्ते इदानीं प्रकृते अत्र परिहासरूपपदार्थः अत्र नैव विवक्षितः इत्येव वक्तव्यं। यतोहि इदानीम् अर्जुनः कीदृशः वर्तते, महति दुःखे सः इदानीं मग्नः वर्तते। तस्मिन् समये इदानीं भगवता उपदेशः आरभ्यते। तस्मिन् स्थले तु भगवतः परिहासः नैव युज्यते इति स्थितिः। यतोहि परिहासो नाम कः, अनुचिताचरणप्रकाशनेन लज्जोत्पादनानुकूलव्यापारः परिहासः। प्रकृते इदानीम् अर्जुनस्य इदानीं भ्रमः वर्तते। तद्भ्रमं निवर्तयितुम् इदानीं प्रकृते भगवान् परिहासं करोति इति नैव चिन्तयितुं शक्यते। यतोहि लज्जोत्पादनं नैव इदानीं भगवता कर्तव्यं। यतोहि लज्जा तु दुःखं च द्वेषविषयः इति कृत्वा इदानीमेव शोके निमग्नस्य अर्जुनस्य कथं भगवान् दुःखान्तरं जनयितुं प्रवर्तते। अतः अवश्यम् अत्र अनुचिताचरणप्रकाशनेन लज्जोत्पादनानुकूलव्यापाररूपपरिहासः भगवता क्रियते इति नैव चिन्तयितुं शक्यते इति कृत्वा अत्र भगवतः कुत्र तात्पर्यमस्ति, तत्र लज्जोत्पादने तु भगवतः तात्पर्यमेव नास्ति, किन्तु अनुचितार्थप्रकाशने तु तात्पर्यं वर्तते। तत् प्रकृते उपयुज्यते। यतोहि विवेकोत्पत्तये इतः परं कश्चन भ्रमः वर्तते, तदर्थं सदुपदेशः कर्तव्यः। किमर्थम् उपदेशः, त्वया तु किञ्चित् अनुचितम् आचरितं, तर्हि अनुचितं यत् त्वया आचरितं तत् प्रदर्श्य खलु इदानीम् उपदेशः प्रदर्शनीयः अस्ति। अतः एतादृश उपदेशे कृते सति अर्जुनस्य लज्जा भवति न वा इति तु अन्यो विषयः, परन्तु लज्जा भवतु इत्येतदर्थं तु भगवान् नैव उपदेशं करोति इति कृत्वा अत्र अनुचितार्थप्रकाशने एव भगवतः तात्पर्यं, न तु लज्जोत्पादने इति कृत्वा तत्र परिहासपदार्थस्वरूपान्तर्गतं तत् प्रकृते न विवक्षितम् इति तद्योतयितुम् इव शब्दः इत्येव युक्तं। तथा च प्रकृते परिहासपदार्थः कः, अनुचिताचरणप्रकाशानुकूलव्यापारः गौणः स एव वक्तव्यः इति कृत्वा परिहासार्थम् इदं वाक्यम् इत्यपि न युज्यते इति कृत्वा अत्र अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे इति अस्यापि वाक्यस्य इदानीं हितशासकत्वं हितोपदेशरूपत्वं वक्तुं शक्यते इति कृत्वा अस्यापि श्लोकस्य शास्त्रान्तर्गतत्वम् अस्त्येव इति कृत्वा इदानीम् अशोच्यानन्वशोचस्त्वम् इत्यारभ्यैव इदानीं गीताशास्त्रारम्भः इत्यपि उक्त्वा मम प्रथमाध्याये यद् वक्तव्यमस्ति तदत्र उपसंहरामि। यतिपतिपदपद्मबन्धानुबन्धानुसन्धायिनः वरवरमुनिवर्य सम्बन्धिनः प्रतिदिनमनुभूय भूयो न भूयासमायास भूः। अनाघ्रातावद्यं बहुगुणपरीणाहि मनसो दुहानं सौहार्दं परिचितमिवाथा विगहनं पदानां सौभ्रात्रादनिमिषनिषेव्यं श्रवणयोः त्वमेव श्रीर्मह्यं बहुमुखयवाणी विलसितम्।